सानामन्द्रेशमोर्जन्महानदेनर्वागस्मानमुदुष्टवेदो अयं मुहूर्तस्तु मुहूर्तस्तु आजुम्यामस्तं वृक्षालय आजुम्यांगेश्वाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा अस्तं वृक्षालय गोविन्दाय नमः विष्णुनाय सूदराय नमः त्रिगुणाय नमः श्रीधराय नमः श्रीकेशाय नमः नामाय दामोदराय नमः कृष्णाय वासुदेवाय नमः प्रद्युम्नाय धानमो प्रसादवाय नमः दोक्षदाय नाथमानं क्षदाञ्जनार्दनं वेदाय नमः श्रीकृष्णाय नमः श्रीकृष्णं नमो नमः बुद्धिस्वजातवेदो भग्ननिर्दमः वशोगच्छम महिमावजीवनं सदिशा दिशामानो एकं चेर्जातवेदो गामश्वम्बरचन्द्रो अभे भ्रदज्ञागश्रिया महापरिपातया दीपाराधनं मुहूर्तस्तु मुहूर्तस्तु उत्तिष्ठन्दो उतवसाचाः एतं वर्गदशामृतेन ब्रह्मासमार्थे ॐ भूः ओमाभोज्योतिरसमृतं ब्रह्म भोर्भवस्वरोम् उपार्थ समस्तक्षद्वारा समर्मयशब्दमरशुभ्रीत्यर्थो शुभनन्तरमा विष्णुराज्ञं प्रवर्तमानस्य ब्रह्मणादिपरार्धेष्वतवराकल्पे वैवस्वतमन्त्रे कलिङ्गप्रथमवादे जम्बूद्वीपे भरतवर्षे भरतगङ्गे मेरार्दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णावतारप्रदेशे भगवतालय भगवत्सिंह श्रीकोटिङ्गानक्षत्रे समस्तदेवतां ब्राह्मणमुच्चेन सन्निधो अस्मिन् वर्तमाने विवाहरिक चान्द्रमाणे श्री स्वस्ति श्री पराभावनं संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे पौर्णम्यन्तवासरवसरस्तु सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं नवशेनुष्ठायां शुभदो श्रीमान् गोत्रः कश्यप ऋषिगोत्रोद्भवस्य भगवती भगीरथनामधेयस्य धनमतीतमदस्य भविष्य श्रीनम्यः ओम अनिरुद्धनामधेयस्य श्रीवर्धननामधेयस्य साहुकुमारं सरस्वती कर्णाकटाक्ष प्रसाद सिद्धिरस्तु सुज्ञ गोत्रोद्भवस्य भास्करनामधेयस्य सूर्यकुमारी नम्यः अनुराग चंदननामधेयस्य सूर्यवर्धननामधेयस्य साहुकुमारं श्रीमान सर्वदाः वशिष्ठस्य गोत्रोद्भवस्य जगन्नाथ साई गोकर्णनामधेयस्य साई प्रसन्ननम्यः आदित्यनामधेयस्य साई शरत्नामधेयस्य साई शरणनामधेयस्य साहुकुमारं कागितालगोत्रोद्भवस्य तोटप्रसादनामधेयस्य मानसनम्यः गौतमी प्रियानम्यः बिन्दुप्रियानम्यः साहुकुमारं सभानमनमजुमान्यानं साहुकुमारं श्यामस्तैरतरीवजा भयारर्गेश्वर्या रुद्रस्तु धनुरसि शुभगोत्रोद्भवस्य शामिनीनामधेयस्य बालमुरुगन्नामधेयस्य अनन्यनम्यः सरला विवेकनामधेयस्य साहुकुमारं मार्कण्डेय गोत्रोद्भवस्य साई कृष्णनामधेयस्य सत्य बालगुणनामधेयस्य सत्य दिव्य धन्वी श्री महालक्ष्मीनम्यः मोक्षितनम्यः सत्यनारायणनामधेयस्य साहुकुमारं व्यापाराभिवृद्धिरस्तु मनस्सङ्कल्पिताफलसिद्धिरस्तु वसुबालगोत्रोद्भवस्य श्रवणकुमारनामधेयस्य श्वेतामांसनम्यः नाग श्रीहरिनम्यः साहुकुमारं नाग कात्यायनीनम्यः साहुकुमारं महालक्ष्मीनम्यः साहुकुमारं कश्यपगोत्रोद्भवस्य प्रियरंजन दास जकुलनामधेयस्य गीतानम्यः सरलानम्यः जनरंजन दास नामधेयस्य साहुकुमारं काश्यपगोत्रोद्भवस्य साईकृष्णनामधेयस्य ललिता रमाकुमारीनम्यः मणिसाई मनोहरीनम्यः साहुकुमारं श्रीमान् सर्वदाः शनकुलगोत्रोद्भवस्य गुंडा विजयलक्ष्मीनम्यः विनय चंदननामधेयस्य श्रवन्तिनम्यः आश्रितानम्यः वर्षितानम्यः साहुकुमारं श्रीमान् सर्वदा गोत्रोद्भवस्य वस्त्रकुलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य साहुकुमारं सभानमनं जुमान्यानं साहुकुमारं जयश्रीनम्यः चरणनामधेयस्य साहुकुमारं श्रीमान् सर्वदा गोत्रोद्भवस्य वनशलगोत्रोद्भवस्य भुवनेश्वरीनम्यः साहुकुमारं काशी कौशिकस्य गोत्रोद्भवस्य अत्लूरी नागेश्वर नामधेयस्य ब्रह्मराम्बरमधेयस्य षण्मुखप्रियानम्यः नागसूर्यतेजनामधेयस्य साहुकुमारं ताटपालमहर्षिगोत्रोद्भवस्य जयकोटेश्वरनामधेयस्य मोहिताबालीनामधेयस्य मोहितबालीनम्यः यशोवर्धननामधेयस्य मुकेशवर्धननामधेयस्य महेशवर्धननामधेयस्य साहुकुमारं पशुनीलगोत्रोद्भवस्य वीराञ्जनेयनामधेयस्य शिवकुमारनामधेयस्य श्रीः गिरीश शिवकुमारनम्यः गिरीशनामधेयस्य टाक्वी प्रिय महालक्ष्मीनम्यः साहुकुमारं
श्रीमान् सर्वदा गोत्रोद्भवस्य गङ्गालगोत्रोद्भवस्य देवी रमणा रेड्डी नमदेस्य परिगीं अंबिका सोनी नम्यः देवी गुरु कृषिकेश नाम रेड्डी नमदेस्य देवी सुनीता साई नमदेस्य साकुटुम्बानां मिथुनकुलगोत्रोद्भवस्य गिल्ली रामचंद्रराव नमदेस्य रमादेवी नम्यः बद्रीनाथ नमदेस्य श्वेता नम्यः सहस्र नम्यः ऋत्विक नम्यः साकुटुम्बानां ऋत्विक नामदेस्य साकुटुम्बानां गोरिडम सिरमल्ल गोत्रोद्भवस्य नागेन्द्र कुमार नमदेस्य लक्ष्मी रजनी नम्यः धीरज वर्मा नमदेस्य रवीना नम्यः साकुटुम्बानां गार्गेश गोत्रोद्भवस्य अवदानं सुब्रह्मण्य नमदेस्य रमादेवी नम्यः आनंद गणेश श्रीकांत शर्मा नमदेस्य आनंद सुब्रह्मण्य उमाकांत शर्मा नमदेस्य साकुटुम्बानां श्रीमान सर्वदा गोत्रोद्भवस्य गौतम गोत्रोद्भवस्य कोलम श्रीनिवास नमदेस्य ब्रह्मामरी श्रीविद्यानम्यः श्रीकांत कुमार श्रीकांत नमदेस्य श्रीनिकेत नमदेस्य साकुटुम्बानां सभान्नमानं जुमान्यानं साकुटुम्बानां क्षामस्तरधर्या विजयाभयारार्गेश्वर्यामुद्रस्व धर्मार्थकं मोक्ष चतुर्भुजमुषार्थसिद्धिरस्तु मनस्सङ्कल्पिताफलसिद्धिरस्तु श्रीमतः जनगणोल गोत्रोद्भवस्य कृष्णाय नामधेयस्य सुनीता नामधेयस्य तनिष् नामधेयस्यां सह कुटुम्बानां क्षमशरीरविजयाभयायुः आरोग्यैश्वर्यसिद्धिरस्तु यजमानस्य आयुरारोग्यैश्वर्यामुद्रस्तु मनस्सङ्कल्पिताफलसिद्धिरस्तु आयुरारोग्यैश्वर्यामुद्रस्तु जन्म नक्षत्रवशात् नाम नक्षत्रात् जन्मांशवशात् ये ग्रहाः अरिष्टस्थाने स्थिताः तेषां ग्रहाणामत्यन्तानुकूल्यताफलसिद्धिरस्तु जन्माभ्यासादि जन्म प्रभृति एतत् क्षणपर्यन्तं मध्ये वर्तिनाकालवर्तिने दक्षिणामूर्ति अनुग्रहप्रसादसिद्ध्यर्थम् आयुरारोग्यैश्वर्यावृद्ध्यर्थं श्री दक्षिणामूर्ति देवता दत्तात्रेयदेवं यजमानस्य मनस्सङ्कल्पिताफलसिद्ध्यर्थं श्री दत्तात्रेय देवताभ्यो नमः ध्यानावाहनादि षोडशोपचारपूजां करिष्ये तदंग कलशाराधनं करिष्ये कलशे गन्धपुष्पाक्षते अलङ्कृत्य हस्तेन साध्य ओम कलशे शतावत् पवित्र परिशिच्यते उक्तैर्यज्ञेषु वर्तते आपो वायुगं सर्वं विश्वाभूतान्यम प्राणावोपविश्वाभोर्नमापमृतमाप सम्राडाभो विराडाभ स्वराडाभ चन्दागुस्याभो ज्योतिगुषाभो ज्योतिषाम सत्यं सर्वा देवता भोर्भोस्वराभों गंगे जयमने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धुगावरी जलेस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रादि कृष्णवेण्यादि गौतमी भागीरथी प्रख्याता पञ्चगङ्गा प्रकीर्तिताः श्री महागणमेधा दक्षिणा ओम दत्तात्रेय देवताभ्यो नमः पादयोः वाद्यं समर्पयामि पूजा द्रव्यान् संप्रोक्ष देवमात्मानं संप्रोक्ष वं गणानां गणपति मवामहे त्वं कवीनां कुमश्रवस्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नोदभिस्थिरसादनं श्री महागणाधिपतिं प्रार्थनं पूर्वक नमस्कारान् समर्पयामि ओम अवधूत सदानंद परब्रह्म स्वरूपिणे विदेह देह रूपाय दत्तात्रेय नमोस्तुते दत्तात्रेय स्वामिने नमो नमः ध्यायामि आवाहयामि नवरत्नगन्ध हेम सिंहासनार्थं पुष्पं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धात्मनं समर्पयामि शिरसि स्नापयामि आभोष्टाम्य भोस्थानं जयात्र महेरणा शिक्षये यवशब्दमस्तसवजतेनः औषधेरव मात्रः तस्मात् अर्घ्यमं शिक्षान्मुनः आभोजने दाग्नः शुद्धादकस्नानं समर्पयामि दत्तात्रेय स्वामिने नमः वस्त्रम् अभिवस्त्राः स्वसराण्यर्षाविदेन सुदिगा भूयमानः अभिचन्द्रावृतमेन हरण्यामिश्वान्नतमः दत्तात्रेय स्वामिने नमः वस्त्रार्थं पुष्पं समर्पयामि यज्ञापवेतं ब्रह्मं पवित्रं जापधैर्य सहजं रस्तातु आयुष्यमर्घ्यं दं शर्वं यज्ञापवेतं मम सुतेजः दत्तात्रेय स्वामिने नमः यज्ञोपवितार्थमक्षतान् समर्पयामि श्रीगन्धं गन्धद्वारान्धरादर्शामि केवशाङ्ग्रेषणी ईश्वरेकं सर्वभूतानन्दामविभये श्रियं दत्तात्रेय स्वामिने नमः गन्धान्धारयामि आयनेतपरायणेतोर्वारन्दपुष्मिनी अर्धाक्षमुदरे एकानि समुद्रस्य गृहाय मे दत्तात्रेय स्वामिने नमः अलङ्करणार्थं पुष्पं समर्पयामि पुष्पाक्षते पूजयामि
ओम दत्तात्रेयाय नमः। ओम अनगाय सुताय नमः। ओम दत्ताय नमः। ओम मातृपुत्राय नमः। ओम महामणये नमः। ओम योगीन्द्राय नमः, योगीन्द्राय नमः। ओम पुण्यपुरुषाय नमः। ओम देवाशाय नमः। ओम जगदीश्वराय नमः। ओम परमात्मने नमः। ओम परमेश्वर ब्रह्मणे नमः। ओम सदानंदाय नमः। ओम जगद्गुरवे नमः। ओम नित्यानंदाय नमः। ओम निर्विकाराय नमः। ओम निर्विकल्पाय नमः। ओम निरंजनाय नमः। ओम गुणात्मकाय नमः। ओम गुणातीताय नमः। ओम ब्रह्मा विष्णु शिवात्मकाय नमः। ओम नानारूपधराय नमः। ओम नित्याय नमः। ओम नित्याय नमः। ओम शांताय नमः। ओम दत्ताय नमः। ओम दत्ताय नमः। ओम कृपानिधये नमः। ओम भक्तिप्रियाय नमः। ओम भवहाराय नमः। ओम भगवते नमः। ओम भवनाशाय नमः। ओम आदिदेवाय नमः। ओम महादेवाय नमः। ओम सर्वेशाय नमः। ओम भुवनेश्वराय नमः। ओम वेदान्तवेद्याय नमः। ओम वरदाय नमः। ओम वरदाय नमः। ओम हरये नमः। ओम अव्याय नमः। ओम विश्वरूपाय नमः। ओम हरये नमः। ओम सच्चिदानंदाय नमः। ओम सर्वेशाय नमः। ओम योगीशाय नमः। ओम भक्त वत्सलाय नमः। ओम दिगंबराय नमः। ओम दिव्यमूर्तये नमः। ओम दिव्यभूषणाय नमः। ओम अनादि सिद्धाय नमः। ओम सुलभाय नमः। ओम भक्तवांछित दयाकाय नमः। ओम एकाय नमः। ओम अनेकाय नमः। ओम अद्विताय नमः। ओम निगमगमंडिताय नमः। ओम भक्ति मुक्ति ओम प्रदात्रे नमः। ओम गात्रवीर्य वरप्रदाय नमः। ओम शाश्वतांगाय नमः। ओम विश्वोदात्मने नमः। ओम विश्वात्मने नमः। ओम विश्वतोमुखाय नमः। ओम सर्वेश्वराय नमः। ओम सदास्तुत्याय नमः। ओम सर्वमंगलदयाकाय नमः। ओम शिल्कालंकाय नमः। ओम निरावासाय नमः। ओम निर्विकल्पाय नमः। ओम निराश्रयाय नमः। ओम पुरुषोत्तमाय नमः। ओम लोकनाथाय नमः। ओम पुरुषाय नमः। ओम अनघाय नमः। ओम अपरमेज्ञाय नमः। ओम अनंताय नमः। ओम अद्यन्तरहित कृतये नमः। ओम संसारवदनाग्ने नमः। ओम भवसागरधारकाय नमः। ओम श्रीनिवासाय नमः। ओम विशालाक्षाय नमः। ओम क्षीराब्धिशयाय नमः। ओम अच्युताय नमः। ओम सर्वपापक्षयकराय नमः। ओम तपात्रयानिरवराय नमः। ओम लोकेशाय नमः। ओम सर्वभूतेशाय नमः। ओम व्यापकाय नमः। ओम करुणामयाय नमः। ओम ब्रह्मादिमंडिताय नमः। ओम मुनिवध्याय नमः। ओम स्तुतिप्रियाय नमः। ओम नामरूपक्रियातीताय नमः। ओम निसुराय नमः। ओम निर्मलात्मकाय नमः। ओम मयाधीशाय नमः। ओम महात्मने नमः। ओम महादेवाय नमः। ओम महेश्वराय नमः। ओम व्याघ्रचर्मांधराय नमः। ओम नागकुंडलभूषणाय नमः। ओम सर्वलक्षण संपूर्णाय नमः। ओम सर्वसिद्धिप्रदायकाय नमः। ओम सर्वज्ञाय नमः। ओम करुणासिद्धये नमः। ओम सर्वहाराय नमः। ओम सदाशिवाय नमः। ओम सव्याद्रिदिवासाय नमः। ओम सर्वात्मने नमः। ओम भवबंधन विमोचकाय नमः। ओम विश्वाम्बराय नमः। ओम विश्वनाथाय नमः। ओम जगन्नाथाय नमः। ओम जगत्रेन्द्रवे नमः। श्री दत्तात्रेयाय नमः। नानाविध परिमलपत्रपुष्पाक्षतान् समर्पयामि। परिमल धूपमाग्रापयामि। ओम दत्तात्रेयाय नमः। धूपोऽयं प्रतिगृह्यताम्। धूपमाग्रापयामि।
దీపం దర్శయామి లోకదీపానంతరం శుద్ధ ఆచమనీయాన్ని సమర్పయామి నైవేద్యం ओम भूर्भुवस्वः सवतर्वरेण्यं भर्गवतवसतिमय धियायानं प्रचोदयात् सत्यं तवर्तेन परिषिञ्चामि अमृतमस्तु अमृतमस्तंसि श्री दत्तात्रेय स्वामिने नमः नारिकेल रंभा फल सहित काश्मीर फल बीज फल मधुर फलानि निवेदयामि। ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानीं समर्पयामि द्रवं सर्वे नष्टवृक्षालयं बाधवृक्षालयं शुद्ध आचमनीयानि समर्पयामि धरं हरयति नीराजनम् पुगिबलैश्च कर्पूरैर्नागबलितैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं विनिर्वृताम् दत्तात्रेय स्वामिने नमो नमः। मुखवासनार्थे ताम्बूलानि समर्पयामि ताम्बूलं चूर्णानन्तरं शुद्ध आचमनीयानि समर्पयामि इतरं हरयति नीराजनं दर्शयामि। नीराजनानन्तरं शुद्ध आचमनीयानि समर्पयामि नमस्करोमि। हर नमः पार्वतीपतये हर हर महादेव हर। ओम धातापरस्तात् मंत्रपुष्पम् ओम नीलतायुर्मध्यस्ताद्दुल्लेखे भास्वर नीवारसोतवत्तन्मे पीताभास्पत्य नोपमा तस्याय मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म सशिवः स हरिसेन्द्र सोऽक्षरः परमेश्वराट् राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे कामान् कामकामाय मह्यो कामेश्वरो वै श्रवणो दधातु देवाय वै श्रवणाय महाराजाय नमः। ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरोर्नमः। तश्चरति बोधेषु गृहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं षट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः भावोज्य धीरसमृतं ब्रह्म भूर्भुवस्वरोम् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवोम्। श्री दत्तात्रेय स्वामिने नमो नमः। పాదాంగయోః దివ్య స్వర్ణ మంత్ర పుష్పాంజలిం సమర్పయామి। అందరూ కూడా నమస్కారం చేసుకోండి శిరస్సు వంచి ఆత్మ ప్రదక్షిణీకృత్య ఇది సాష్టాంగ నమస్కారాన్ని సమర్పయామి। తతః పునః పూజాం చ కరిష్యే చతుర్మంజారయామి చామరాభ్యాన్ వీచయామి నృత్యం దర్శయామి గీతాన్ శ్రావయామి ఆందలికాన్ ఆరోహయామి అశ్వాన్ ఆరోహయామి గజాన్ ఆరోహయామి समस्त राज्योपचार देव्योपचार भक्त्योपचार शक्त्योपचार मंत्रोपचार क्षीरोपचार शास्त्रोपचार पूजा समर्पयामि। यस्य स्मृत्यान् पूजा क्रियादिषु न्यूनं सम्पूर्णताङ्ग्यात् सद्यं मन्त्रदवक्षतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं मन्त्रहीनं क्रियाहीनं भक्तिहीनं दत्तात्रेय यत्पूजितं मया देव परिपूर्णं तदस्तुते। अनया ध्यानावाहनादि षोडशोपचार पूजनेन भगवान् सर्वात्मिकः एतत्फलं श्री परमेश्वरार्पणमस्तु तत्सद्ब्रह्मार्पणमस्तु। అందరూ నమస్కారం చేసుకొని చెప్పండి అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష శ్రీ దత్తాత్రేయ అపరాధ పూర్వక సాష్టాంగ నమస్కారాన్ సమర్పయామి। నమస్కారం చేసుకు మనసులో ఉన్న సంకల్పాన్ని మనసులో ఉన్న కోరిక స్వామివారికి చెప్పుకోండి। యజమానస్య అపరాధ సాష్టాంగ నమస్కారాన్ని సమర్పయామి।
यजमानस्य आयुरारोग्यैश्वर्यामृतधरस्तु धर्मार्थमोक्ष चतुर्विधपुरुषार्थस्तु तथास्तु संकल्पिताफलसिद्धिरस्तु यजमानस्य आयुरारोग्यैश्वर्यामृतधरस्तु यजमानस्य वृत्ति व्यापार उन्नत उद्योगामृतधरस्तु यजमानस्य दत्तात्रेयानुग्रहप्रसादसिद्धिरस्तु तथास्तु मनस्संकल्पिताफलसिद्धिरस्तु तथास्तु स्वस्ति प्रजाभ्यः परिपालयन्तः न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। మరొక 5 నిమిషాల్లో మళ్ళీ దక్షిణామూర్తి దగ్గర పూజా కార్యక్రమం మొదలవుతుంది. కావున 50 మంది భక్తులు ఇచ్చేసి మళ్ళీ లైవ్లో పూజా కార్యక్రమాన్ని దర్శించవలసిందిగా కోరుచున్నాము. ఆజమ్య దస్తం ప్రక్షాళ్య ఓం కేశవాయ స్వాహ ఓం నారాయణాయ స్వాహ ఓం మాధవాయ స్వాహ మస్తం ప్రక్షాళ్య గోవిందాయ నమః గోవిందాయ నమః విష్ణుమాయ సోదరాయ త్రికవామనాయ నమః శ్రీధరాయ నమః శ్రీకృష్ణాయ దామాన దామోదరాయ కృష్ణాయ వాసవాన ప్రద్యుమ్నాయ నమః అనిరుద్ధాయ నమః పురుషోత్తమాయ దోక్షదాయ నాసమాన సదాయ జనార్దనం వేదరాయ నమః శ్రీకృష్ణాయ నమః శ్రీకృష్ణ బ్రహ్మణే నమో నమః కృష్ణ భగవతసాచాయ ఇదం వర్గదేశం రాజనం బ్రహ్మ సమార్భే ఓం సిద్ధ బ్రహ్మణాది ప్రార్థే శ్వతప్రాకల్వై वैवस्वतमृतगलिंगमृतमादि जम्बोद्वीप भरतवर्षे भरतखंडे मेरठ दक्षिण दिग्भागे श्रीशैल ईशान प्रदेश कृष्णा गोदानमदेश भवताल भूगोत्सनद श्रीगोलिंगम क्षेत्र आंध्रदेश आंध्रगोनि सालग्राम हरिविश्वेश्वरसंदो अस्मिन् वर्तमान व्यवहारिक चांद्रमणि स्वस्थ श्री पराभवनं संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे पौर्णम्यान्तो वासरवसरस्तु सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकन्ना एवं गणमशेषष्ठायां शुभदो श्रीमान् श्रीमतः गोत्रोद्भवस्य कश्यपऋषिगोत्रोद्भवस्य भगीरथुडु नामधेयस्य धर्मवती समदस्य भविश्रेणम्यः अनिरुद्धनामधेयस्य श्रीवर्धन नामधेयस्य साकुमानं सुरज्ञगोत्रोद्भवस्य भास्कर नामधेयस्य सूर्यकुमारनम्यः अनुरागचन्दन नामधेयस्य सूर्यवर्धन नामधेयस्य साकुमानं वसिष्ठगोत्रोद्भवस्य जगन्नाथ साई गोकर्णं नामधेयस्य साई प्रसन्नम्यः आदित्यनम्यः साई शरद नामधेयस्य साई शरणम्यः साकुमानं गायत्रीगोत्रोद्भवस्य तोट प्रसाद नामधेयस्य मानसनम्यः गौतमी प्रियानम्यः बिंदु प्रियानम्यः साकुमारं धनुराशि शिवगोत्रोद्भवस्य सामिनीनम्यः बालमुर्गन नामधेयस्य अनन्यनम्यः सरला विवेक नामधेयस्य साकुमारं मार्कण्डेय गोत्रोद्भवस्य चिन्तल साई कृष्ण नामधेयस्य सत्य बालगुणानम्यः सत्य बालगुणानमधेयस्य धन्वी श्री महालक्ष्मण्यः मोक्षधनम्यः सत्यनारायण नामधेयस्य साकुमारं बसबालगोत्रोद्भवस्य कणेश श्रवण कुमार नामधेयस्य शाश्वत मानसरम्यः नाग श्रीहरि नामधेयस्य नाग कात्यायनी नम्यः साकुमारं कश्यप गोत्रोद्भवस्य प्रियरंजन दास जटकुल नामधेयस्य गीतानम्यः सरलनम्यः जनरंजन दास नामधेयस्य साकुमारं काश्यपगोत्रोद्भवस्य साई कृष्ण नामधेयस्य ललिता रमा कुमारनम्यः मणि साई मनोहरिनम्यः सह कुमारं शणकुलगोत्रोद्भवस्य गुंडा विजयलक्ष्मणम्यः विनयचंदन नामधेयस्य श्रवणदिनम्यः आश्रितनम्यः वर्षितनामधेयः सह कुमारं वस्त्रकुलगोत्रोद्भवस्य श्रीनिवासलो नामधेयस्य जयश्रीनम्यः चरण नामधेयस्य ओम वनशलगोत्रोद्भवस्य भुवनेश्वरीनम्यः साकुमारं काश्यप कौशिकगोत्रोद्भवस्य आत्लूरी नागेश्वरो नामधेयस्य ब्रह्मराम्बनम्यः षण्मुखप्रियनम्यः नागसूर्यतेज नामधेयस्य साकुमारं तारिबालगोत्र महर्षिगोत्रोद्भवस्य जयकोटेश्वरो नामधेयस्य योगिता बालिनम्यः अशोक वर्धन नामधेयस्य मुकेश वर्धन नामधेयस्य महेश वर्धन नामधेयस्य साकुमारं वसुनेल गोत्रोद्भवस्य वीरांजन नामधेयस्य शिवकुमार नामधेयस्य गिरीश नामधेयस्य तान्सी प्रिय महालक्ष्मण्यः साकुमारं गंगाल गोत्रोद्भवस्य देवी रमादेवी रेड्डी नामधेयस्य रमणारेड्डी नामधेयस्य परिगी अंबिका सौनीनम्यः देवी कृषिकेशन रेड्डी नामधेयस्य देवी सुन्निता साई नामधेयस्य साकुमारं मिथुनकुलगोत्रोद्भवस्य रामचंद्र नामधेयस्य रमादेवीनम्यः बद्रीनाथ नामधेयस्य श्वेतनम्यः सहस्रनम्यः ऋत्विक्नम्यः साकुमारं गोरीगाड सिरिमल्लु गोत्रोद्भवस्य नागेंद्र कुमार नामधेयस्य लक्ष्मी रजनीनम्यः
धीरजवर्मणमदेस्य रविनम्यः सह ब्रह्माणं गार्गेयसगोत्रोद्भवस्य अवधानं सुब्रह्मण्यनमदेस्य रमादेवन्यः अनंत गणेश श्रीकांतन शर्मणमदेस्य अनंत सुब्रह्मण्य रमाकांत शर्मणमदेस्य सह ब्रह्माणं अनंत सुब्रह्मण्य उमाकांत शर्मणमदेस्य सह ब्रह्माणं गौतमसगोत्रोद्भवस्य श्रीनिवास नमदेस्य ब्रह्मरे श्रीदिव्यरम्यः श्रीकांतानमदेस्य श्रीनिकेतनमदेस्य साम्मानं सभानमनं जुमान्यानं श्रीमान् द्रवदः गोत्रोद्भवस्य जुमानस्य गोत्रस्य काशी सूर्यगोत्रोद्भवस्य मासेट्टे वीरबाल वेंकट मुरलीकृष्णनमदेस्य जाह्नवीदेवनम्यः शैलेशनमदेस्य सायन ज्योतिष सायनमदेस्य षण्मुख शैलेशनमदेस्य सागुमानं सभानमनं जुमान्यानं सागुमानं क्षमस्तरधर्य विजयाभयाराज्ञेश्वर्यामुद्रस्तु विजयाभयाराज्ञेश्वर्यामुद्रस्तु धर्मार्थकं मोक्ष चतुर्विधपुरुषार्थसिद्धिरस्तु यजमानस्य मनस्सङ्कल्पतापसिद्धिरस्तु आयुरारोग्यैश्वर्यामुद्रस्तु दक्षिणामूर्ति अनुग्रहप्रसादसिद्धिरस्तु दक्षिणामूर्ति स्वामिने नमः ध्यानवाहनादि षोडशोपचारपूजा च भगवान् सर्वात्मकः ध्यानवाहनादि षोडशोपचारपूजां करिष्ये ध्यानम् ॐ गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः श्री दक्षिणामूर्ति स्वामिने नमः ध्यायामि आवाहयामि नवरत्नगर्द हेमसिंहासनार्थं पुष्पं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि केशुद्धात्मनं समर्पयामि शिरस्नामयामि अपोष्टामि अपवस्थानमुज्जयत्न महेर्नक्षते यौषधोमस्तस्य वजदिनः औषधरो मात्रः तस्मात् अर्घ्यमं शिक्षान्मुदा आपोजनेदाग्नः शुद्धरस्नानं समर्पयामि श्रीमेधादक्षिणामूर्ते स्वामिने नमः वस्त्रं विवस्त्रः असुदराण्य शब्दनासुदिगा भूयमानः अभिचन्द्रावृतमेन हिरण्याविश्वान्मुद्रो देवसोम वस्त्रार्थं विश्वं समर्पयामि यज्ञावेदं ब्रह्मं पवित्रं जापतेर्यत्सहजं रसादो आयुष्यमर्गं मृतं शर्मणं यज्ञं वेदं नमस्तेजः यज्ञावेदार्थं विश्वं समर्पयामि श्रीमेधा दक्षिणामूर्ते स्वामिने नमः श्रीगन्धं गन्धद्वारान्धरादर्शान्त्योष्टाङ्गरेशिनी ईश्वरे गन्धर्वभूतानं काम्यपवये श्रियं श्रीगन्धान्धारयामि आयनेते परायणे दुर्वाः अरन्तुष्णीः अर्धाश्रमनरीः गानसमुद्रस्य गृहाय मे अनङ्गनार्थं कुङ्कुमान् धारयामि पुष्पाक्षते पूजयामि ॐ श्रीमेधा दक्षिणामूर्ते स्वामिने नमः श्रीमेधा दक्षिणामूर्ते स्वामिने नमः ओं विद्यारूपिणे नमः ओं महायोगिने नमः ओं शुद्धविज्ञानाय नमः ओं विनाकाकृते नमः ओं रत्नांकृत सर्वांगाय नमः ओं रत्नमालिने नमः ओं जटाधराय नमः ओं गंगाधराय नमः गंगाधराधारिणे नमः ओं अंचलावासिने नमः ओं सर्वज्ञानिने नमः ओं रमादिनृते नमः ओं अप्रमेयाय नमः ओं योगिनिधये नमः ओं तारकाय नमः ओं भक्तवत्सलाय नमः ओं ब्रह्मरूपिणे नमः ओं जगद्व्यापिने नमः ओं विष्णुमूर्तये नमः ओं पुरान्तकाय नमः ओं मोक्षावाहाय नमः ओं चर्मावासने वासते नमः ओं पीताम्बर ओं विभूषणाय नमः ओं मोक्षसिद्धये नमः ओं मोक्षदायिने नमः ओं दानवारये नमः ओं जगत्प्रदये नमः ओं विद्यादारिणे नमः ओं शुक्लदाय नमः ओं विद्यादायिने नमः ओं गणाधिपाय नमः ओं पापाश्रुति संहाग्ने नमः ओं शशिमौलिये नमः ओं महासरस्वानाय नमः ओं सामाप्रियाय नमः ओं स्वयं साधवे नमः ओं सर्वदेवात्मने अमृताय नमः ओं हस्तवन्यदाराय नमः ओं श्रीमते नमः ओं मृगादारिणे नमः ओं शंकराय नमः ओं यज्ञानाय नमः ओं क्रतोधर्मिणे नमः ओं यज्ञामोक्त्रे नमः ओं
यमान्तकाय नमः ओम भक्तानुग्रहमूर्तये नमः ओम भक्तसैन्याय नमः ओम वृषाध्वजाय नमः ओम भस्मोद्दोलिता सर्वांगाय नमः ओम अक्षमालधराय नमः ओम महते नमः ओम त्रयीमूर्तये नमः ओम परमात्मे ब्रह्मणे नमः ओम नागराज्यलंकारकृताय नमः ओम शान्तरूपाय नमः ओम महाविज्ञाने नमः ओम सर्वलोकविभूषणाय नमः ओम अर्धनारीश्वराय नमः ओम देवाय नमः ओम मुनीशेन्याय नमः ओम सुतोत्तमाय नमः ओम व्याख्यान देवाय नमः ओम भगवते नमः ओम अग्निचंद्रार्कलोचनाय नमः ओम जगत्सृष्टे नमः ओम जगद्रोक्ते नमः ओम जगद्वंशिने नमः ओम त्रिलोचनाय नमः ओम जगद्गुरवे नमः ओम महादेवाय नमः ओम महानंद परमाय नमः ओम जटाधारिणे नमः ओम महावीराय नमः ओम ज्ञानदेवात्मे अलंकारकृताय नमः व्योमगंगा जलस्नानाय नमः ओम सिद्धसंघाय सम्मार्चिताय नमः ओम तत्त्वमूर्तये नमः ओम महायोगिने नमः ओम महासारसत्त्वप्रदाय नमः ओम व्योममूर्तये नमः ओम भक्तनामामिष्ट कामफलप्रदाय नमः ओम वीरमूर्तये नमः ओम वीरूपिणे नमः ओम तेजोमूर्तये नमः ओम अनामयाय नमः ओम वेदांग तत्त्वज्ञाय नमः ओम चतुरष्टात्कधारिणे नमः ओम भवरोग भयतन्विने दंसिने नमः ओम भक्तनामप्रियाय नमः ओम योगी नीलग्रीवाय नमः ओम ललाटाक्षाय नमः ओम गजाचारिणे नमः ओम ज्ञानादाय नमः ओम योग आरोगिणे नमः ओम कामदानाय नमः ओम तपस्विने नमः ओम विष्णुवल्लभाय नमः ओम ब्रह्मचारिणे नमः ओम संन्यासिने नमः ओम गृहस्थकामकरणाय नमः ओम दन्तसमवन्तां श्रेष्ठाय नमः ओम सर्वरूपदयानिधये नमः योगपट्टाभिरामाय नमः ओम वीणाधारिणे नमः ओम विचेतनाय नमः ओम प्रज्ञानगोचराय नमः ओम मुद्रापुस्तकधाराय नमः ओम हिंकारिदि रोगाणां विनाहान्त्रे नमः ओम सर्वेश्वराय नमः ओम सुरेश्वराय नमः श्री मेधादक्षिणामूर्तये नमः नानाविध परिमलपत्रपुष्पाक्षतान् समर्पयामि। ओम धूपमाग्रापयामि वनस्पत्युद्भवे दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयानि समर्पयामि। नैवेद्यम् ओम भूर्भुवः स्वः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं धियो प्रचोदयात् सत्यन्तवर्तेन परिषिञ्चामि। अमृतमस्तु अमृतवसन्ति मेधादक्षिणामूर्तये नमः। नारिकेल अमृतहारान् निवेदयामि। ओम प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। मध्य मध्यपानं समर्पयामि। उत्तरावसनर्पयामि। हस्तौक्षालयामि पादौक्षालयामि। शुद्ध आचमनीयानि समर्पयामि। ताम्बूलं पुष्परसिकर्पूरे नागवल्लीधरेशं मुक्ताक्षण्यं समायुक्तं ताम्बूलं प्रतिगृह्यतां। ताम्बूलं समर्पयामि। ताम्बूलचरणानन्तरं शुद्ध आचमनीयानि समर्पयामि। ताम्बूलचरणानन्तरं शुद्ध आचमनीयानि समर्पयामि।
कर्पूर नीराजनम् नीराजनानन्तरं शुद्ध आचमनीयानि समर्पयामि नमस्करोमि। हर नमः पार्वतीपतये हर हर महादेव हर। अथ मंत्रपुष्पम् ओम निरतयद मध्यस्थ कृतुल्येके बभास्वरा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः राजाधिराजाय प्रसंय साहिने समेखा मांगामगामाय मक्ष्यं कुबेराय वैश्रवणाय ओम तद्ब्रह्मा ओम तदात्मा ओम तत्सर्वम् अमृतशरति भूतेषु गृहायां विश्वमूर्तिषु त्वं तदाभावो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरोम् श्रीमेधा दक्षिणामूर्तये नमो नमः। पादार्लयोः दिवस्वन्न मन्त्रपुष्पाञ्जलिं समर्पयामि। आत्मप्रदक्षिणीकृत्य इति साष्टांग नमस्काराणि समर्पयामि। అందరూ కూడా శిరస్సు ఉంచి నమస్కారం చేసుకోండి। तदा पुनः पूजां शतमाचरयामि चामराभ्यां वीचयामि नृत्यं दर्शयामि गीतां श्रावयामि अश्वानारोहयामि गजानारोहयामि समस्त राज्योपचार देवोपचार शक्त्योपचार भक्त्योपचार मंत्रोपचार पूजानि समर्पयामि। यस्य स्मृत्याति नमोख्यतम पूजा क्रियादिषु न्यूनं सम्पूर्ण दानशुद्धिवन्दितमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनोदाशना यत्पूजितं मया देव परिपूर्णं तदस्तते। अनया ध्यानावाहनात् षोडशोपचारपूजनेन भगवान् सर्वात्मकः एतत्फलं श्री दक्षिणामूर्ति स्वामी देवता अर्पणमस्तु तत्सत् ब्रह्मार्पणमस्तु। అందరూ కూడా నమస్కారం చేసుకొని చెప్పండి। అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష శ్రీ పరమేశ్వర అపరాధ పూర్వక సాష్టాంగ నమస్కారాన్ సమర్పయామి। అందరూ కూడా నమస్కారం చేసుకుని మనసులో సంకల్పం మనసులో కోరిక స్వామివారికి చెప్పుకోండి। अस्यां श्रुतितो पुरुषं ब्राह्मण सहायनां सर्वेषां गोत्राणां सह कुटुम्बानां क्षमस्यवीर्यविजय आयुः आरोग्यैश्वर्यशताफलसिद्धिरस्तु। यजमान शरीरे संपूर्ण आरोग्यताफलसिद्धिरस्तु। यजमानस्य जातकरीत्या गोचाररीत्या ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त अनुकूलिताफलसिद्धिरस्तु। यजमानस्य उद्योगे व्यापारे व्यवसाये अनुकूलताफलसिद्धिरस्तु। यजमानस्य कुमारस्य कुमार्त्याः परीक्षायां राष्ट्रस्थायोत्तीर्णताफलसिद्धिरस्तु। यजमानस्य कुमारस्य कुमार्त्याः श्री मेधा दक्षिणामूर्ति अनुग्रह कटाक्षदाफलसिद्धिरस्तु। यजमानस्य संकल्पित सर्वकार्यदिग्विजयोस्तु। यजमानस्य श्री मेधा दक्षिणामूर्ति देवता अनुग्रह कटाक्षदाफलसिद्धिरस्तु। एतत्फलं श्री परमेश्वरार्पणमस्तु तत्सत् ब्रह्मार्पणमस्तु।